नमस्ते, मम नाम विश्वडी राव। अहम् इदानीं भगवद्गीतायाः प्रथमोऽध्यायं वदामि। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। श्रीकृष्णपरब्रह्मणे नमः। श्रीमद्भगवद्गीता अतध्यानश्लोकाः। ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवश्यिनीं भगवद्गीतां अष्टादशाध्यायिनीं अम्बत्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम्। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। श्रीकृष्णपरब्रह्मणे नमः। श्रीमद्भगवद्गीता अथ प्रथमोऽध्यायः अर्जुनविषादयोगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः। मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानेकं व्यूढं दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत्। पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मूं व्यूढान् द्रुपदपुत्रेण तव शिष्येन धीमत। अत्र शूरा महेश्वास भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितान् काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैव्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो रौपदेयाश्च सर्व एव महारथाः। अस्माकं तु विशिष्ठायै तान्निबोधद्विजोत्तमा नायका मम सैन्यस्य सन्न्यासं तान् ब्रवीमि ते। भवान् भीष्मश्च कर्णश्च कृपश्च समितञ्जयः। अश्वत्थामाविकर्णश्च सौमदत्तस्तथैव च अन्यै च बहवः शूरा मदत्ते त्यक्तजीविताः। नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं। पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम्। अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि। तस्य सञ्जनयन् हर्षन् कुरुवृद्धः पितामहः। सिंहनादं विनद्योच्छैः शङ्खं दद्मौ प्रतापवान्। ततः शङ्खाश्च भेरश्च पणवानकगो